இன்று முதல், அதாவது 31/8/2025 முதல் 14/9 செப்டம்பர் மாதம் 14ஆம் தேதி வரை இந்த 15 நாட்களும் சிரவண மகாலட்சுமி விரத தினங்கள். இந்த 15 நாட்களும் மகாலட்சுமிக்கு உரித்ததான மகாலட்சுமியை வணங்கினால் உடனடி கைமேல் பலன் தரக்கூடிய சக்தி வாய்ந்த தினங்களாக கருதப்படுகின்றன. அப்படி இந்த 15 நாட்களுள் ஏதாவது ஒரு நாளோ அல்லது 15 நாட்களுமோ மகாலட்சுமியை மனதார தியானித்து கொண்டு வீட்டில் உள்ள பூஜை அறையில் விளக்கு ஏற்றி வைத்துவிட்டு இந்த லக்ஷ்மி சகஸ்ரநாமத்தை மனமுருகி கேளுங்கள். எப்பேற்பட்ட கஷ்டங்களும் நீங்கும், வறுமை நீங்கும், தரித்திர நிலை மாறும், பொருளாதார நெருக்கடி நீங்கும், கணவன் மனைவிக்குள் அந்யோன்யம் அதிகரிக்கும் என்பதாக 16 செல்வங்களையும் மகாலட்சுமி வழங்கிக் கொண்டே இருப்பாள் என்பதாக பலஸ்ருதியை கொண்ட மகாலட்சுமி சகஸ்ரநாம ஸ்தோத்திரத்தை தான் இப்போ நம்ம பாராயணமானது செய்ய போகிறோம். பொறுமையாக நிறுத்தி நிதானமாக மனதில் வாங்கி கொண்டு கேளுங்கள். கட்டாயம் மகாலட்சுமி மனமிறங்கி நம்முடைய பிரார்த்தனைகள் வேண்டுதல்கள் அனைத்தையும் நிறைவேற்றியே வைப்பாள். ஸ்ரீ மகாலட்சுமி சஹஸ்ரநாம ஸ்தோத்ரம். அஸ்ய ஸ்ரீ மகாலட்சுமி சஹஸ்ரநாம ஸ்தோத்ர மகாமந்திரஸ்ய ஸ்ரீ மகாவிஷ்ணுர் பகவான் ரிஷிஹி அனுஷ்டுப் சந்தஹ ஸ்ரீ மகாலட்சுமீர் தேவதா ஸ்ரீம் பீஜம் ஹ்ரீம் சக்திஹி ஹ்ரைம் கீலகம் ஸ்ரீ மகாலட்சுமி பிரசாத சித்தியர்த்தே ஜபே விநியோகः. தியானம். பத்மானனே பத்மகரே சர்வலோகைக பூஜிதே சாநித்யம் குரு மே சித்தே விஷ்ணுவக்ஷஸ்தலஸ்திதே பகவத்தக்ஷிணே பார்ஷ்வே ஸ்ரீயம் தேவீமவஸ்திதாம் ஈஸ்வரீம் சர்வபூதானாம் ஜனனீம் சர்வதேகினாம் சாருஸ்மிதாம் சாருததீம் சாருநேத்ரானனப்ருவம் சுகபோலாம் சுகர்ணாக்ரண்யஸ்தமௌக்திககுண்டலாம் சுகேஷாம் சாருபிம்போஷ்டீம் ரத்னதுங்ககணஸ்தனீம் அலகாக்ரைரளினிபை அலங்கிருதமுகாம்புஜாம் லசத்கனகசங்காசாம் பீனசுந்தரகந்தராம் நிஷ்ககண்டீம் ஸ்தனாலம்பிம் முக்தாஹாரவிராஜிதாம் நீலகுந்தலமத்யஸ்தமாணிக்யமகுடோஜ்வலாம் சுக்லமால்யாம்பரதராம் தப்தஹாடகவர்ணினீம் அனன்யசுலபைஸ்தைஸ்தை குணைः சௌம்யமுகைர்நிஜைः அனுரூபானவத்யாங்கீம் அரே நித்யானபாயினீம். அத ஸ்தோத்ரம். ஸ்ரீர்வாசுதேவ மகிஷி புஷ்பிரதானேஸ்வரேஸ்வரீ அச்சித்யானந்த விபவா பாவா பாவ விபாவினீ அஹம் பாவாத்மிகா பத்மா சாந்தானந்த சிதாத்மிகா பிரம்ம பாவம் கதா த்யக்த பேதா சர்வஜகன்மயீ ஷாட்குண்ய பூர்ணா த்ரயந்த ரூபாத்மானபகாமினீ ஏகயோக்யா சூன்ய பாவா கிருதிஸ்தேஜ பிரபாவினீ பாவ்ய பாவக பாவாத்ம பாவ்யா காமதுகாத்ம பூக பாவா பாவமயீ திவ்யா பேத்ய பேதக பாவனீ ஜகத்குடிம்பின்யகிலா தாரா காம விஜృంభిணீ பஞ்சகிருத்யகரி பஞ்சசக்திமய்யாத்மவல்லபா பாவா பாவானுகா சர்வசம்மதாத்மோபகூஹினீ அப்ருதக்சாரிணி சௌம்யா சௌம்யரூபவ்யவஸ்திதா ஆத்யந்தரகிதா தேவி பவபாவ்யஸ்வரூபிணீ மகாவிபூதிः சமதாம் கதா ஜோதிர்கணேஸ்வரீ சர்வகாரியகரி தர்மஸ்வபாவாத்மாக்ரதஸ்திதா ஆக்ஞா சமவிபக்தாங்கி ஞானானந்தக்ரியாமயீ ஸ்வாதந்த்யரூபா தேவோரஸ்திதா தத்தர்மதர்மிணீ சர்வபூதேஸ்வரி சர்வபூதமாதாத்மமோகினி. सर्वाङ्गसुन्दरी सर्वव्यापिनी प्राप्तयोगिनी। विमुक्तिदायिनी भक्तिगम्या संसारतारिणी। धर्मार्थसाधिनी व्योमनिलया व्योमविग्रगा। पञ्चव्योमपदी रक्षव्यावृतिः प्राप्य पूरिणी। आनन्दरूपा सर्वाप्तिशालिनी शक्तिनायिका। हिरण्यवर्णा हैरण्यप्राकारा हेममालिनी। प्रस्फुरत्ता भद्रहोमावेशिनी रजतस्रजा। स्वाज्ञाकार्यमरा नित्यसुरभिर्व्योमचारिणी। योगक्षेमवगा सर्वसुलभेच्छाक्रियात्मिका। करुणाघ्राणतमुखी कमलाक्षी शशिप्रभा। कल्याणदायिनी कल्याकलिकल्मषनाशिनी। प्रज्ञापरिमितात्मानुरूपा सत्योपयाचिता। मनोज्ञेया ज्ञानगम्या नित्यमुक्तात्मसेविनी। कर्तृशक्तिः सुगगणा भोक्तृशक्तिर्गुणप्रिया। ज्ञानशक्तिरणौपम्या निर्विकल्पा निरामया। अकलङ्कामृताधारा महाशक्तिर्विकासिनी। मगा माया मगानन्दा निस्सङ्कल्पा निरामया। एकस्वरूपा त्रिविधा सङ्ख्यातीता निरञ्जना। आत्मसत्ता नित्यशुचिः परशक्तिः सुखोचिता। नित्यशान्ता निस्तरङ्गा निर्भिन्ना सर्वभेदिनी। असङ्कीर्णा विधेयात्मा निषेव्या सर्वपालिनी। निष्कामना सर्वरसा भेद्या सर्वार्थसाधिनी। अनिर्देश्या परिमिता निर्विकारा त्रिलक्षणा। भयङ्करी सिद्धिरूपा व्यक्ता सदसदाकृतिः। अप्रतर्क्या प्रतिगता नियन्त्री यन्त्रवाहिनी। हार्दमूर्तिर्मगामूर्तिरव्यक्ता विश्वगोपिनी। वर्धमानानवद्याङ्गी निरवद्या त्रिवर्गदा। अप्रमेया क्रिया सूक्ष्मा परनिर्वाणदायिनी। अविगीता तन्त्रसिद्धा योगसिद्धामरेश्वरी। विश्वसोतिर्तर्पयन्ती नित्यतृप्ता मगौषधिः। शब्दाक्वया शब्दसखा कृतज्ञा कृतलक्षणा। त्रिवर्तिनी त्रिलोकस्था भूर्भुवस्वरयोनिजा। अग्राह्याग्राहितानन्ताक्वया सर्वातिशायिनी। व्योमपद्मा कृतधुरा पूर्णकामा महेश्वरी। सुवाच्या वाचिका सत्यकथना सर्वपालिनी। लक्ष्यमाना लक्षयन्ती जगज्ज्येष्ठा शुभावगा। जगत्प्रतिष्ठा भुवनभर्त्री गूढप्रभावती। क्रियायोगात्मिका मूर्तिः कृतब्जस्ता महाक्रमा। परमध्यौ प्रथमजा परमाप्ता जगन्निधिः। आत्मानपायिनी तुल्यस्वरूपा समलक्षणा। तुल्यवृत्ता समवया मोदमाना कगध्वजा। प्रियचेष्टा तुल्यशीला वरदा कामरूपिणी। समग्रलक्षणानन्ता तुल्यभूतिः सनातनी। मगर्तिः सत्यसङ्कल्पा बहुच्छा परमेश्वरी। जगन्माता सूत्रवती भूतधात्री यशस्विनी। मगाभिलाषा सावित्री प्रधाना सर्वभासिनी। नानावपुर्भगुभिता सर्वज्ञा पुण्यकीर्तना। भूताश्रया ऋषिकेश्वरशोकावाजिवाहिका। ब्रह्मात्मिका पुण्यजनी सत्यकामा समाधिभूः। हिरण्यगर्भा गम्भीरा गोधूलिः कमलासना। जितक्रोधा कुमुदिनी वैजयन्ती मनोजवा। धनलक्ष्मी स्वस्तिकरी राज्यलक्ष्मीर्मगासती। जयलक्ष्मीर्मगागोष्ठी होणी माधवप्रिया। पद्मगर्भा वेदवती विविक्ता परमेष्टिनी। सुवर्णबिन्दुर्मगधी महायोगिप्रिया नघा। पद्मे स्थिता वेदमयी कुमुदा जयवाहिनी। संगतिर्निर्मिता ज्योतिः नियतिर्विविधोत्सवा। रुद्रवन्द्या सिन्धुमती वेदमाता मधुव्रता। विश्वम्भरा ऐमवती समुद्रेच्छा विहारिणी। अनुकूला यज्ञवती शतकोटिसुपेशला। धर्मोदया धर्मसेव्या सुकुमारी सभावती। भीमा ब्रह्मस्तुता मध्यप्रभा देवर्षिवन्दिता। देवभोग्या मगा भागा प्रतिज्ञा पूर्णसेवदिः। सुवर्णरुचिरप्रज्ञा भोगिनी भोगदायिनी। असुप्रदोक्तमवधू गायत्री कमलोद्भवा। विद्वत्प्रिया पद्मजिह्वा वरिष्ठा कमलेक्षणा। पद्मप्रिया सुप्रसन्ना प्रमोदा प्रियपार्श्वगा। विश्वभूषा कान्तिमती कृष्णा वीणा रवोत्सुका। रोचिष्करी स्वप्रकाशा शोभमान विहंगमा। देवाङ्कस्ता परिणति कामवत्सा मगामतिः। इल्वलोत्पलनाभादि शमनी वरवर्णिनी। स्वनिष्ठा पद्मनिलया सद्गतिः पद्मगन्धिनी। पद्मवर्णा कामयोनि चण्डिका चारुकोपणा। रतिस्नुषा पद्मधरा पूज्या त्रैलोक्यमोहिनी। नित्यकन्या बिन्दुमालिन्यक्षया सर्वमातृका। गन्धात्मिका सुरसिका दीप्तमूर्तिसुमध्यमा। पृथुश्रोणी सौम्यमुखी सुभगा विष्टरश्रुतिः। स्थितानना चारुदती निम्ननाभिर्मगस्तनी। स्निग्धवेणी भगवती सुकान्ता वामलोचना। पल्लवाङ्घ्रिः पद्ममना पद्मबोधा मगाप्सराग। विद्वत्प्रिया चारुहासा शुभदृष्टिककुद्मिनी। कम्बुग्रीवा सुजगना रक्तपाणिर्मनोरमा। पद्मिनी मन्दगमना चतुर्धंष्ट्रा चतुर्भुजा। शुभरेखा विलासभ्रू सुखवाणी कलावती। ऋजुनासा कलरवा वरारोगातलोदरी। सन्ध्याबिम्बाधरा पूर्वभाषिणी श्रीसमाह्वया। इक्षुचापा सुमशरा दिव्यभूषा मनोहरा। वासवी पाण्डरच्छत्रा करभोरुस्तिलोत्मना। सीमन्तिनी प्राणशक्तिर्विभीषण्यसुधारिणी। भद्रा जया वगा चन्द्रवदना कुटिलालका। चित्राम्बरा चित्रगन्धा रत्नमौलिसमुज्ज्वला। दिव्यायुधा दिव्यमाल्या विशाखा चित्रवागणा। अम्बिका सिन्धुतनया सुश्रोणिः सुमगासना। सामप्रियानमृताङ्गी सर्वसेव्या वराङ्गणा। गन्धद्वारा दुराधर्षा नित्यपुष्टा करीषिणी। देवजुष्टादित्यवर्णा दिव्यगन्धा सुहृत्तमा। अनन्तरूपानन्तस्था सर्वदानन्तसङ्गमा। यज्ञासिनी मगावृष्टिः सर्वपूज्या वषट्क्रिया। योगप्रिया वियन्नाभिः अनन्तश्रीरतीन्द्रिया। योगिसेव्या सत्यरता योगमाया पुरातनी। सर्वेश्वरी सुतरणी शरण्या धर्मदेवता। सुतरा संवृतज्योतिः योगिनी योगसिद्धिदा। सृष्टिशक्तिर्द्योतमाना भूता मङ्गलदेवता। संगारशक्तिप्रबला निरुपाधिपरावरा। उत्तारिणी तारयन्ती शाश्वती समितिञ्जया। मगाश्रीरजगत्कीर्तिः योगश्री सिद्धिसाधनी। पुण्यश्री पुण्यनिलया ब्रह्मश्री ब्राह्मणप्रिया। राजश्री राजकलिता फलश्री स्वर्गदायिनी। देवश्रीरद्भुतकथा वेदश्री श्रुतिमार्गिनी। तमोपगाव्ययनिधि लक्षणा कृतयङ्गमा। मृतसञ्जीविनी शुभ्रा चन्द्रिका सर्वतोमुखी। सर्वोत्तमा मित्रविन्दा मैथिली प्रियदर्शना। सत्यभामा वेदवेद्या सीता प्रणतपोषिणी। मूलप्रकृतिरीशाना शिवदादिप्रदीपिनी। अभिप्रिया स्वैरवृत्तिः रुक्मिणी सर्वसाक्षिणी। गान्धारिणी परगतिस्तत्त्वगर्भा भवा भवा। अन्तर्वृत्तिर्मगा रुद्रा विष्णुदुर्गा मगा बला। मदयन्ती लोकदारिण्यदृश्या सर्वनिष्कृतिः। देवसेनात्मबलदा वसुधा मुख्यमातृका। क्षीरधारा घृतमयी जुह्वती यज्ञदक्षिणा। योगनिद्रा योगरता ब्रह्मचर्या दुरत्यया। सिंहपिञ्छा मगा दुर्गा जयन्ती खड्गधारिणी। सर्वार्तिनाशिनी घृष्टा सर्वेच्छा परिपूरिका। आर्या यशोदा वसुधा धर्मकामार्थमोक्षदा। त्रिशूलिनी पद्मजिह्वा महाकाळीन्दुमालिनी। एकवीरा भद्रकाली स्वानन्द्यन्युल्लसद्गता। नारायणी जगत्पूरिण्युर्वरा दृगिनप्रसूग। यज्ञकामालेलिहाना तीर्थकर्युग्रविक्रमा। गरुत्मदुदयात्युग्रा वाराही मातृभाषिणी। अश्वक्रान्ता रथक्रान्ता विष्णुक्रान्तोरुचारिणी। वैरोचनी नारसिंही जीमूता शुभदीक्षणा। दीक्षाविदा विश्वशक्तिः बीजशक्तिः सुदर्शनी। प्रतीता जगति वन्यधारिणी कलिनाशिनी। अयोध्याच्छिन्न सन्ताना महारत्ना सुखावहा। राजवत्य प्रतिभया नयित्री मगासना। अमृतस्यन्दिनी सीमा यज्ञगर्भा समीक्षणा। आकूतिरिक्यजुस्सामघोषा रामवणुत्सुका। सोमपा माधवी नित्यकल्याणी कमलर्चिता। योगारूढा स्वार्थजुष्टा वह्निवर्णाजितासुरा। यज्ञविद्या गुह्यविद्या अध्यात्मविद्या कृताग्रमा। आप्यायनी कलातीता सुमित्रा परभक्तिदा। काङ्क्षमाणा मगा माया कोलकामामरावती। वीर्या दुःस्वप्नहरा देवकी वसुदेवता। सौदामिनी मेघरता दैत्यदानवमर्दिनी। श्रेयस्करी चित्रलीलैर्काकिनी रत्नपादुका। मनस्यमाना तुलसी रोगनाशिन्युरुप्रदा। तेजस्विनी सुखज्वाला मन्दरेकामृताशिनी। ब्रह्मिष्टावन्निशमनी जुषमाना गुणत्यया। कादम्बरी ब्रह्मरता विदात्युज्ज्वलहस्तिका। अक्षोभ्या सर्वतो भद्रा वयस्या स्वस्ति दक्षिणा। सहस्रास्या ज्ञानमाता वैश्वानर्यक्षवर्तिनी। प्रत्यक्वरा वारवती नूयादुरा सदा। अरुन्धती कुण्डलिनी भव्या दुर्गतिनाशिनी। मृत्युञ्जयात्रा सकरी निर्भया शत्रुसूदिनी। एकाक्षरा सत्पुरन्द्री सुरपक्षा सुरातुला। सकृद्विबाधा सर्वार्तिकी समुद्रपरिशोषिनी। बिल्वप्रियावणी चक्रकृतया कम्बुतीर्थगा। सर्वमन्त्रात्मिका विद्युत् सुवर्णा सर्वरञ्जिनी। भजछत्राश्रया भूतिः वैष्णवी सद्गुणोज्ज्वला। सुषेणालोकविदिता कामसूर्जगदादिभूग। वेदान्तयोनिजिज्ञासा मनीषा समदर्शिनी। सहस्रशक्तिरावृत्तिः सुस्थिरा श्रेयसां निधिः। रोहिणी रेवती चन्द्रसोदरी भद्रमोहिनी। सूर्याकन्या प्रिया विश्वभावनी सुविभाविनी। सुप्रदृश्या कामचारिण्यप्रमत्ता ललन्तिका। मोक्षलक्ष्मीर्जगत्योनिः व्योमलक्ष्मीः सुदुर्लभा। भास्करी पुण्यगेकस्ता मनोज्ञा विभवप्रदा। लोकस्वामिन्यत्युदार्ता पुष्कला जगदाकृतिः विचित्रहारिणी कान्ता वागिनी भूतवासिनी प्राणिनी प्राणदा विश्वा विश्वब्रह्माण्डवासिनी सम्पूर्णा परमोत्सागा श्रीमती श्रीपतिश्रुतिः सयन्ती श्रीयमाणाक्ष्मा विश्वरूपा प्रसादिनी हर्षिणी प्रमथा सर्वा विशाला कामवर्षिणी सुप्रतीका पृष्णिमती निवृत्तिर्विविधा परा सुयज्ञा मधुरा श्रीदा देवरातिर्मगामनाग स्थूला सर्वाकृतिस्थेमा निम्नगर्भमोऽनुदा तुष्टिर्वागीश्वरी पुष्टिगी सर्वादिः सर्वशोषिणी शक्त्यात्मिका शब्दशक्तिगी विशिष्टा वायुमत्युमा आन्वीक्षिकी त्रयी वार्ता दण्डनीतिर्नयात्मिका व्याली सङ्कर्षिणी द्योता मगादेव्यपराजिता कपिला पिङ्गला स्वस्था बलाकी घोषनन्दिनी अजिता कर्षिणी नीतिगी गरुडा गरुडासना आदिन्यनुग्रहा नित्या ब्रह्मविद्या हिरण्मयी मयी शुद्धविदा पृथ्वी सन्तानिन्युषुमालिनी यज्ञाश्रयाख्यातिपरा स्तव्या वृष्टिस्त्रिकालगा सम्बोधिनी शब्दपूर्णा विजयांशुमती कणा शिवा स्तुतिप्रियाख्यातिगी जीवयन्ती पुनर्वसुः दीक्षा भक्तार्तिगा रक्षा परीक्षा यज्ञसम्भवा आर्द्रा पुष्करिणी पुण्या गण्या दारिद्र्यभञ्जिनी धन्या मान्या पद्मनेमी भार्गवी वंशवर्धनी तीक्ष्णप्रवृत्ति सत्कीर्तिगी निषेव्याघविनाशिनी संज्ञा निःसंशया पूर्वा वनमाला वसुन्धरा पृथुर्मगोत्कटा कल्या मण्डलाश्रितमानदा सर्वानित्योदितोदारा जुम्भ्रमाणा मगोदया चन्द्रकान्तोदिता चन्द्रा चतुरस्रा मनोजवा बाला कुमारी युवती करुणा भक्तवत्सला मेदिन्युपनिषन्मिश्रा सुमवीरुर्दणीश्वरी दुर्मर्षणी सुचरिता बोधा शोभा सुवर्चला यमुनाक्षौगिनी गङ्गा मन्दाकिन्यमरालया गोदा गोदावरी चन्द्रभागा कावेर्युदन्वती सिनीवाली कुघूराका वारणा सिन्धुमध्यमा हृद्यस्थितिर्ध्रुवा बुद्धिगी त्रिगुणा गुणगह्वरा पूर्तिर्मायात्मिका स्फूर्तिगी व्याख्या सूत्रा प्रजावती विभूतिर्निष्कला रम्भा रक्षा सुविमला क्षमा प्राप्तिर्वासन्ति कालेका भूरि बीजा महागदा अमोघा शान्तिदा स्तुत्या ज्ञानदोत्कर्षिणी शिखा प्रकृतिर्गोमती नीला कमला कामदुग्विधिः प्रज्ञा रामा परा सन्ध्या सुभद्रा सर्वमङ्गला नन्दा भद्रा जया रिक्ता तिथि पूर्णामृतम्बरा काष्ठा कामेश्वरी निष्ठा काम्या रम्या वरा स्मृतिः शङ्किनी चक्रिणी श्यामा समागोत्रा रमादितिः शान्तिर्दान्तिर्स्तुतिः सिद्धिः विरजात्युज्ज्वलाव्यया वाणी गौरीन्दिरा लक्ष्मीः मेधा श्रद्धा सरस्वती स्वदा स्वागारतिरुषा वसुविद्या धृतिः सगा शिष्टेष्टा च सुचिर्धात्री सुधा रक्षोऽग्न्यजामृता रत्नावली भारतीडा धीरधी केवलात्मदा यासा शुद्धिस्मिता काका नीला राधा मृतोद्भवा परदुर्यास्पदा ह्रीभू कामिनी शोकनाशिनी मायाकृति रसगणा नर्मदा गोकुलाश्रया अर्कप्रभारते बाष्वनिलयेन्दुप्रभद्भुता श्रीकृशानुप्रभा वज्रलम्बना सर्वभूद्मिदा भोगप्रिया भोगवती भोगीन्द्रशयनासना अश्वपूर्वा रतमद्या अस्तिनादप्रबोधिनी सर्वलक्षणलक्षण्या सर्वलोकप्रियङ्करी। सर्वोत्कृष्टा सर्वमयी भवभङ्गापहारिणी वेदान्तस्था ब्रह्मणीति ज्योतिष्मत्यमृतावका भूताश्रया निराधारा संगीता सुगुणोत्तरा सर्वातिशायिनी प्रीतिः सर्वभूतस्थिता सर्वमङ्गलमाङ्गल्या दृष्टा दृष्टफलप्रदा। इति श्रीमहालक्ष्मी सहस्रनामस्तोत्रं सम्पूर्णम्।